श्रीहनुमान् वडवानलस्तोत्रविनियोगः ॐ अस्य श्रीहनुमान् वडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमान् वडवानलदेवता बीजं डीं शक्तिं सौं सौमखिलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहणार्थे मम समस्तरोगप्रशमनार्थम् आयुर् आरोग्य ऐश्वर्याभिर्वृद्ध्यर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रित्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये ज्ञान मनोजवं मारुततुल्यवेगं धीतेन्द्रियं बुद्धिमतां वरिष्ठं वातात्पजं वानरयूथमुख्यं श्रीरामदूतं चरणं प्रबध्ये बडवाननस्तोत्रम् ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते प्रकटपराक्रम नवलीकृतजगतत्रितय यशोवितान् धवलीकृतजगत्त्रितय वज्रदेहरुद्रावतारलङ्कापुरी उदधिबन्धनदशशिरकृतान्तक सीताश्वसनवायुपुत्र अञ्जनी श्रीराम लक्ष्मणानन्दकरकपिसैन्य प्राकार सुग्रीवसायकरणपर्वतोत्पाटन कुमारब्रह्मचारिं गम्भीरनाद सर्वपापग्रहवारण सर्वज्वरोच्चाटन डाकिनीशाकिनीविध्वंसन ॐ ह्रां ह्रीं ॐ नमो भगवते महावीरवीराय सर्वदुःखनिवारणाय मंडल सर्वूत मंडल सर्व मंडलोच्चाटन भूतज्वर एका कज्वर ध्वा कज्वर कज्वर, कज्वर संतापज्वर विषमज्वर तापज्वर महेश्वर वैष्णवज्वरा चिंदी चिंधि यक्ष राक्षस भूत प्रेतपिशाचान् उच्चाटय उच्चाटय स्वाहा ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते ॐ ह्रां ह्रीं ह्रूं ह्रैं रौं रः आं हां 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 ॐ सौं एहि एहि ॐ हं ॐ हं ॐ हं ॐ हं ॐ नमो भगवते श्रीमहाहनुमते श्रवणचक्षुर्भूतानां शाकिनीडाकिनीनां विषमदुष्टानां सर्वविषं हर हर आकाशभुवनं भेदय भेदय छेदय छेदय मारय मारय शोषय शोषय मोहय मोहय ज्वालय ज्वालय प्रहारय प्रहारय शकलमायां वेदय वेदय स्वाहा ॐ रां ह्रीं ॐ नमो भगवते महानुमते सर्वग्रहोच्चाटन परबलं क्षोभय क्षोभय सकलबन्धनमोक्षणं कुर कुरु शिरशूल गुल्मशूल सर्वशूलान् निर्मूलय निर्मूलय तक्षक नागपाशान्तवासुकी यक्षकुल यक्षकुलजगतरात्रीञ्चर दिवाचर सर्पान्निर्विशं कुरु कुरु स्वाहा ॐ रां ह्रीं ॐ नमो भगवते महाहनुमते राजभयचोरभय परमन्त्रपरयन्त्रपरतन्त्र परविद्याश्चेदय छेदय सर्वशत् ृन्नाशय नाशय असाध्यं साधय साधय हुं फट् स्वाहा इति बिभीषणकृतं हनुमद्वडवानलस्तोत्रं सम्पूर्णम्